भाष्यकृते भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वेभ्यः अत्र एतस्मिन् वर्गे अहं मम पक्षतः आशीर्वादान् पाठयामि। सर्वेषां स्वागतमपि करोमि। यथा श्रीमता पद्मकुमारेण उक्तं, मम प्रयासः सर्वेषाम् आत्मज्ञानं यथा भवेत् तथा। प्रस्थानत्रयी यदुच्यते तस्मिन् तु भगवता भाष्यकारेण भाष्यं लिखितं यासु उपनिषत्सु ताः उपनिषदः, भगवद्गीता, ब्रह्मसूत्रम् इति एतत्त्रयं मेलयामश्चेत् तदेव प्रस्थानत्रयमिति उच्यते। परन्तु भगवता भाष्यकारेण शंकराचार्यवर्येण अन्येपि बहवः ग्रन्थाः लघु आकारेण बृहदाकारेण वा लिखिताः सन्ति। सर्वेपि ग्रन्थाः यद्यपि आत्मनः एव विवरणं कुर्वन्ति, परं केचन ग्रन्थाः तथा सन्ति आदौ पठिताः चेत् ज्ञानाय बहु सम्यक् भवति। अतः तया दृष्ट्या इदानीम् अस्माकं वेदांत कक्षायां मया प्रप्रथमम् एषः लघुग्रन्थः साधनपञ्चकं, साधनापञ्चकम्, उपदेशपञ्चकम् इति विविधनाम्ना अस्माभिः सर्वैः ज्ञायते। एषः ग्रन्थः केवलं पञ्चश्लोकानां ग्रन्थः अस्ति। पञ्चश्लोकाः इत्युक्ते पञ्चरत्नानि, पंचरत्नानि इव पंचश्लोकानाम् एषः लघुग्रन्थः। एषः ग्रन्थः इत्युक्ते एते पंचश्लोकाः भगवतः यदा जीवनकार्यं समाप्तं भवति, प्रस्थानं कर्तुं समयः भवति, तदा तत्र विद्यमानाः शिष्याः भगवन्तं प्रार्थयन्ति, कृपया अस्मान् किमपि उपदिशन्तु इति। सामान्यतः आचार्य परंपरायां यदा आचार्याः प्रस्थानं कुर्वन्ति तदा शिष्यः अन्तिमम् उपदेशं प्राप्नुवन्ति। अतः लीला समाप्ति समये भगवता उपदिष्टाः एते श्लोकाः सन्ति, पंचश्लोकाः। एते ये पंचश्लोकाः सन्ति अत्र साधन रूपेण सन्ति। अर्थात
मुख्य साधनम गौण साधनम उभयमपि एतेषु पंचसु श्लोकेषु विद्यन्ते। आहत्य 40 सोपानानि सन्ति। अतः साधना निमित्तं विशिष्य श्लोकाः सन्ति, पुनः तानि साधनानि सन्ति। अतः कदाचित् साधना पंचकम, कदाचित् साधन पंचकम इत्यपि उच्यते। भगवतः विषये वयं जानीमः, बह्व्यः कथाः सन्ति, परन्तु विशिष्य कालड्यां भगवतः जन्म, भगवतः माता पिता शिवगुरुः तथा च आर्यम्बा विशिष्टा माता, द्वयोः प्रार्थनाम् अंगीकृत्य भगवान् शिवः यदा वरं ददाति तदा सः पृच्छति कीदृशः पुत्रः अपेक्षते। दीर्घायुषी चेत् अल्पबुद्धिः, अल्पायुषी चेत् विशिष्टः कश्चन विद्वान्। तदानीं बहु विचिन्त्य द्वाभ्याम् उक्तं विशिष्टा बुद्धिः पुत्रः एव भवतु, अल्पायुषी चेतपि न कापि चिंता। अतः वयं जानीमः, कथासु यथा उच्यते भगवतः आयुष्यं केवलं 16 वर्षाणि एव आसन्, परन्तु 32 वर्षाणाम् आयुष्यं प्राप्तम्। अधिकम् आयुष्यं यदासीत् तद् भगवता वेदव्यासेन प्रदत्तम् आयुष्यम्। अतः भगवतः विषये यथा उच्यते 8 वर्षेषु सर्वेषां वेदानाम् अध्ययनं भगवान् समापयति। 8 वर्षे चतुर्वेदी, 12 सर्वशास्त्रवित्, सर्वेषां शास्त्राणाम् अध्ययनं समाप्तं भवति। 16 कृतवान् भाष्यं, यदा 16 वर्षीयः भवति तावता भाष्यं सर्वं समाप्तं भवति। भाष्यं यदा समाप्तं भवति तदा तस्य भाष्यस्य उपदेशस्य ज्ञानस्य प्रसाराय कालः अपेक्षितः इति विचिन्त्य वेदव्यासेन पुनः 16 वर्षाणि दीयन्ते। अतः 32 वर्षाणि भवन्ति। तस्मात् 32 मुनिरभ्यगात् इति उच्यते। एवं सामान्येन कथनेन वयम् अवगन्तुं शक्नुमः यत् भगवतः जीवनं संपूर्णं समग्रस्य राष्ट्रस्य कृते केवलं न, अपितु सर्वेषामपि जीवानां कृते तेषां लोककल्याणाय परमपुरुषार्थ प्राप्त्यर्थमेव संपूर्णं जीवनम् अत्र अस्माभिः द्रष्टुं शक्यते। अतः उपदेशात्मकः ग्रन्थः, अतः उपदेशपञ्चकं वक्तुं शक्नुमः। साधनात्मकमस्ति, अतः साधनापञ्चकं वक्तुं शक्नुमः। 40 साधनानि उक्तानि सन्ति, अतः साधनपञ्चकम् इत्यपि उच्यते। साधनपञ्चकं यदा उच्यते तदा साधनम् इत्युक्ते किम्? वयं जानीमः, वयं तु संस्कृतेन अभ्यासं कुर्मः, अतः अस्माकं सर्वाणि अपि पदानि, सर्वेपि शब्दाः तेषां विशिष्टः अर्थः भवति। शब्दानाम् उत्पत्तिः प्रायः अस्माकं यानि क्रियापदानि, ये धातवः सन्ति तेभ्यः
शब्दानाम् उत्पत्तिः भवति। अतः साधनम् इत्यत्र धातुः साधि, साध धातु, साध इति वदामः, साधि, तत्र ल्युट् प्रत्ययेन साधनमिति एतस्य शब्दस्य निर्माणं भवति। अर्थात् साध्यते कर्म निष्पाद्यते अनेन इति। साध्यते इति, साध्यते इत्युक्ते कर्म निष्पाद्यते अनेन इति साधनम्, एतस्य अर्थः भवति। इदानीं साधनम् अस्ति चेत् साधनं तु कदापि लक्ष्यं न भवति, अर्थात् साध्यं न भवति। साधनम् इत्युक्ते उपकरणं, यतः साध्यते अनेन, अनेन इत्युक्ते अनेन उपकरणेन वयं साधयामः, तस्मात् तद् उपकरणमेव साधनम्। अतः उपकरणम् इति लक्ष्यं कदापि न भवति। तदा साध्यम् इति चिन्तनीयं भवति। साध्यम् इति किम्? पुनः साध्यम् एतस्य पदस्य निर्माणार्थं व्याकरणदृष्ट्या ण्यत् प्रत्ययस्य आवश्यकता भवति। अतः ण्यत् प्रत्ययद्वारा कृदन्तेषु एते प्रत्ययाः आगच्छन्ति। अतः ण्यत् प्रत्ययद्वारा साध्यम् इति। साध्यम् इत्युक्ते किम्? साध्यम् इत्युक्ते साधकः साधनेन यत् निष्पादयति, यस्य निष्पादनं करोति, यत् प्राप्नोति, अर्थात् यत् प्राप्तुं साधकः विभिन्न कारकाणाम् उपयोगं करोति। साधकः स्वयं कर्ता, कर्मकारकं तस्य साध्यं, करणकारकं तस्य साधनं, यन्निमित्तं प्राप्यते मोक्षाय प्राप्यते तस्मात् तद् संप्रदानं, कुतः प्राप्यते तदपादानम्। एवं कारकाणि, विभिन्नानि कारकाणि उपयुज्य साध्यं साधयति साधकः। अतः साधकः यथा साधनं तत् साधयितुं साधकः, तस्य लक्ष्यं साध्यम्। अतः साधकः, अत्रापि नुल् प्रत्यय द्वारा साधक पदस्य निर्माणं भवति, अर्थात् साध्यति, निष्पादयति कार्यमिति यः सः साधकः। एवं साधन शब्दद्वारा अत्र उपयुज्यमानं शब्दत्रयमपि वयं दृष्टवन्तः विशेषरीत्या। अर्थात् किंचन साध्यमस्ति तत् मह्यम् अपेक्षते, तदर्थम् अहं किंचन उपकरणम् उपयुज्य तत् साधयामि। अतः साध्यं, तत् साधयितुं यदुपकरणं तत् साधनं, 40 साधनानि अत्र सन्ति। पुनः साध्यमस्ति आत्मनः ज्ञानम्। आत्मा इत्युक्ते चैतन्यं, सदा सर्वदा स्मरणीयम्। आत्मा इत्युक्ते चैतन्यं, चैतन्यम् इत्युक्ते ब्रह्म। चैतन्यं नाम ब्रह्म मात्रमेव, ब्रह्म विहाय न किमपि चैतन्यं, न किमपि चेतनम्। अतः यदा कदापि सामान्यतया प्रश्नः भवति आत्मा इत्युक्ते किं, तदा आत्मा इत्युक्ते चैतन्यं, चैतन्यम् इत्युक्ते ब्रह्म। अतः अहं यदा आत्मत्वेन स्वात्मानं सम्यक्तया अवगच्छामि तदा ब्रह्म किम्, आत्मा किं, चैतन्यं किम्, अहं कः इति स्पष्टं ज्ञानं भवति। एतदर्थमेव एतानि सोपानानि सन्ति। अतः साध्यं ब्रह्म चैतन्यम् इत्युक्ते आत्मा, अर्थात् आत्मज्ञानाय साधनानि। आत्मा इत्येव अत्र ज्ञातव्यः विषयः अस्ति। तदर्थं साध्यं साधनानि तदर्थम्। अतः आत्मा ज्ञातव्यः इत्युक्ते बहिः गत्वा कुत्रचित् तस्य ज्ञानं प्राप्तव्यमिति नास्ति। तत्तु स्वस्य ज्ञानमेव प्राप्तव्यमस्ति।
अतः साधकः कः? अहं स्वयमेव साधकः। अत्र साधकः अहं, साध्यम् अपि अहम्। यतः अहम् इत्यस्य स्पष्ट ज्ञानं मम नास्ति। मम आत्मनः स्पष्ट ज्ञानं यदा नास्ति तदा अहं स्वात्मानं आत्मरूपेण स्पष्टतया न जानामि। अहं भिन्नरूपेण स्वात्मानम् अंगीकरोमि। तदेव अत्र ज्ञातव्यमस्ति। अतः साधकः अहं, साध्यमपि अहं। चैतन्यं ब्रह्म परमात्मा तदेव साध्यम्। तदर्थं साधनानि सन्ति। अतः साधनानि अत्र द्विधा सन्ति। एकम् एतद् यत् ज्ञानमस्ति, यथा अन्यत् सर्वं सामान्य ज्ञानं भवति ज्ञातुं, तथा एतद् नास्ति। वयम् अग्रे तद्विषये किञ्चित् चिन्तयामः। वस्तुतः आरम्भतः पूर्वम् एतत् प्रस्तावना मात्रमेव अस्ति, भूमिका अस्ति। यः विषयः ज्ञातव्यः अस्ति, यत् पठनीयमस्ति, तस्मिन् विषये किञ्चित् अस्माभिः पूर्वतः ज्ञातव्यं, वयं किं पठितुं गच्छन्तः स्मः इति। तात्पर्यम् एतदेव, सामान्यं विषयं ज्ञातुं सामान्यं ज्ञानम् आवश्यकं भवति। सामान्यं ज्ञानम् इन्द्रियादिभिः प्राप्यते, परम् इन्द्रियातीतम् अगोचरं यदस्ति, इन्द्रियैः यत् ज्ञातुं न शक्यते, मनसः कार्यं नास्ति, वचसा अपि ज्ञातुं न शक्यते, तत् ज्ञातुं किमपि विशेषम् उपकरणम् आवश्यकं, विशेष साधनानि आवश्यकानि। अतः यत् उपकरणं, विशेषम् उपकरणम् अस्ति, तदपि अस्मिन्नेव अस्ति, मयि एव अस्ति, भवति एव अस्ति। अस्माकं मनः, अस्माकं बुद्धिः तद् ज्ञातुम् उपकरणमस्ति। परन्तु मनः बुद्धिः यावत् कालपर्यन्तं शुद्धं न भवति, हृदयं कालुष्यरहितं न भवति, मलरहितं न भवति, तावत् कालपर्यन्तं एतस्य सूक्ष्मज्ञानस्य अस्माकं मनसि प्रभावः न भवति। वयं तद् अवगन्तुं न शक्नुमः। अतः मनसः शुद्ध्यर्थं, हृदयस्य कालुष्य निष्कासनार्थम् इत्यर्थः, शुद्ध बुद्धिः यथा भवेत् तदर्थं कानिचन साधनानि अत्र निरूप्यन्ते। पुनः तेनेव क्रमेण आत्मनः ज्ञानार्थमपि साधनानि अत्र निरूप्यन्ते। अतः अत्र सामान्य साधनानि अपि सन्ति, गौण साधनानि अपि सन्ति इति एकः विषयः। द्वितीयमस्ति, साधकः इति उच्यते, तदा प्रश्नः भवति, एतस्मिन् लोके सर्वेपि मनुष्याः, सर्वे मानवाः, सर्वः अपि जीवः साधकः एव अस्ति। सः यत्किमपि साधयन् एव अस्ति। जीवने यत्किमपि अर्जनं करोति, यत्किमपि कार्यं करोति, तत् किञ्चन उपकरणं स्वीकृत्य तत् साधयति। अतः साधयति इति अर्थं यदि पश्यामः, तदा सः सर्वः अपि साधकः अस्ति एव। भगवता श्रीकृष्णेन भगवद्गीतायां 3 अध्याये 5 श्लोके उक्तं, न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत्। वयं जानीमः, कार्यते ह्यवशः कर्म सर्व प्रकृतिजैः गुणैः भगवता उक्तम्। अर्थात प्रत्येकमपि जीवः एकमपि क्षणं तथा न जीवति यदा किमपि सः न करोति। किमपि यत्किमपि यदि सः कर्मेन्द्रियाणाम् उपयोगं न करोति, तदानीमपि
उपविश्य मनसा चिन्तनं करोति, कर्मेन्द्रियेषु वाणी व्यवहारः अस्ति, तत्र चलनादि क्रिया नास्ति, हस्तः अपि एकम् इन्द्रियमस्ति, तस्य उपयोगः नास्ति, परन्तु जिह्वायाः उपयोगं कृत्वा शब्द निष्पादनेन व्यवहारं करोति, तदपि कर्म अस्ति। अतः कर्मेन्द्रिय द्वारा कर्म शरीरेण नास्ति, कर्मेन्द्रियैः अस्ति। कर्मेन्द्रियैः नास्ति, बुद्ध्या अस्ति, अंतरिन्द्रिये अस्ति, ज्ञानेन्द्रियेण अस्ति, चक्षुरिन्द्रियादि द्वारा अस्ति। तदपि नास्ति, नेत्रे निमील्य तिष्ठति, अहं श्रोत्रयोः उपयोगं न करोमि इति चिन्तयित्वा तिष्ठति, तदा मनसि विचारं करोति, बुद्ध्या चिन्तयति। अतः एकमपि क्षणं तथा नास्ति यदा सः किमपि न विचारयति, किमपि न चिन्तयति, अर्थात किमपि न करोति इति वक्तुं न शक्यते। विचारं करोति डुक्रिय धातोः उपयोगः अस्ति। चिन्तनं करोति, चिन्तयति, लटि अर्थात लकारेषु प्रयोगः अस्ति। लकारेषु प्रयोगः इत्युक्ते करणमेव, क्रिया एव। अतः कश्चित् अपि मनुष्यः तथा नास्ति यः किमपि न करोति इति वक्तुं शक्यते। अर्थात सः साधयति, सर्वः अपि साधकः अस्ति। पुनः प्रयोजनम् अनुद्दिश्य मन्दोपि न प्रवर्तते, प्रयोजनं विना तु कोऽपि किमपि न करोति। अर्थात सः साधकः निष्प्रयोजनं किमपि करोति इति नास्ति, तस्य प्रयोजनम् अस्ति, किमपि कुर्वन् भवति। जीवने व्यवहारे सर्वाः अपि क्रियाः किमपि प्रयोजनम् उद्दिश्य प्रचलन्ति, किमपि प्राप्तुम् एव वयं प्रयासं कुर्मः। जलमपि प्राप्तव्यं चेत् हस्तयोः उपयोगं कृत्वा जलं स्वीकुर्मः, पातव्यं चेत् हस्तेन स्वीकृत्य पिबामः। अतः सर्वत्र किमपि प्रयोजनं भवत्येव। अस्तु, इदानीं बृहदारण्यके एकः मन्त्रः अस्ति, तस्मिन् विषये किञ्चित् चिन्तयामः। तत्र किं प्रयोजनमिति अस्माभिः द्रष्टुं शक्यते। कश्चन प्रातः उत्थाय स्नात्वा उद्योगार्थं गच्छति, किमपि कार्यं करोति, आजीविका संचालनाय कार्यं करोति, कुत्रचित् कार्यालये कार्यं करोति, कुत्रचित् कार्यालये कार्यं कारयति। सर्वविधमपि कार्यं तस्य प्रयोजनम् उद्दिश्य अस्ति। तत् प्रयोजनं सर्वं सुखप्राप्तये अस्ति। परन्तु एषः मन्त्रः किं वदति? असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतंगमय। अत्र असतः सद्गमय अर्थात अनित्येभ्यः ये अनित्य विषयाः, अनित्य पदार्थाः, असत् पदार्थाः सन्ति, यत्किमपि तस्मात् सत् सत्तत्वं प्रति मां गमय, नयतु इत्यर्थः। तथैव तमसः अंधकारात् अर्थात अज्ञानात्, अज्ञानमेव अंधकारः अस्ति, अज्ञानात् ज्योतिः गमय, प्रकाशं प्रति नयतु अर्थात ज्ञानं प्रति नयतु, अज्ञानतः ज्ञानं प्रति, असत्तः सत् प्रति, पुनः मृत्योः अमृतं प्रति। मृत्युः इत्युक्ते नश्वरं यत्किमपि अस्ति जगति तत्सर्वं नश्वरमस्ति,
परन्तु एकम् अस्ति किमपि यत् नश्वरं नास्ति, यस्य नाशः नास्ति, यत् नित्यमस्ति, अनित्यात् नित्यं प्रति नयतु, अनन्तं प्रति नयतु, यत् लिमिट्लेस् अस्ति, यस्य लिमिट् नास्ति, तत् प्रति नयतु। अत्र एतत्त्रयं सत् प्रति नयनं, ज्ञानं प्रति नयनं, तथैव अमरत्वं प्रति नयनम्। अत्र न तु इडली अस्ति, न तु दोसा अस्ति, न रोटिका अस्ति, न अन्नमस्ति, न वाहनमस्ति, न विमानमस्ति, न भूमिः अस्ति, न सेवकाः सन्ति। अत्र तादृशाः केऽपि पदार्थाः न सन्ति यन्निमित्तं जगति सर्वः अपि मानवः प्रयत्नरतः अस्ति। एषा अपि अपेक्षा अस्ति, एतदिच्छति, एषा स्पृहा अस्ति। सत्यं, ज्ञानं, पूर्णता, सत्यं प्राप्तुं, ज्ञानं प्राप्तुं, पूर्णतां प्राप्तुं सर्वेषां मनसि एषा स्पृहा अस्ति। एषा स्पृहा अन्य पदार्थेभ्यः भिन्न स्पृहा अस्ति। अतः एतद् यत् वयम् इच्छामः, एतत् सर्वं प्राप्तुं भिन्न साधनानि आवश्यकानि भवन्ति। अतः तदर्थमत्र साधनानां पृथक् निरूपणमपि अस्ति। 40 साधनेषु तेषामपि समावेशः अस्ति। विषयाः सन्ति जगति यत् किमपि अस्ति, सर्वेपि पदार्थाः। तान् पदार्थान् प्राप्तुं 4 प्रकाराः सन्ति। एकम् आप्यम्, द्वितीयः प्रकारः अस्ति उत्पाद्यम्, तृतीयः प्रकारः अस्ति संस्कार्यम्, चतुर्थः प्रकारः अस्ति विकार्यम्। आप्यम् अथवा प्राप्यं प्र उपसर्ग पूर्वक, प्राप्यम् आप्लिगतौ धातुः अस्ति, प्राप्त्यर्थे आप्यमपि भवति, प्राप्यमपि कर्तुं शक्नुमः। इदानीं सृष्ट्यां यत् किमपि अस्ति, यस्य निर्माता ईश्वरः अस्ति, तान् पदार्थान् वयं स्वीकुर्मः। जलमस्ति उदाहरणं यथा, अथवा वयं निर्माणं न कृतवन्तः, अन्ये निर्माणं कृतवन्तः, तदपि अस्माकं कृते आप्यं भवति। उदाहरणं यथा जलम् आप्यमस्ति चेत् उत्पाद्यं तदेव जलम् उत्पाद्यमपि भवितुमर्हति। वयं मिनरल वाटर प्राप्तुं किमपि स्थापयामः, यन्त्रं स्थापयामः, अतः तदेव जलं भिन्नरीत्या वयम् उत्पादयामः, अतः तद् उत्पाद्यम्। एतत्तु सामान्यम् उदाहरणमस्ति। अन्यानि सन्ति, यथा कृषिकाः कृषिकार्यं कुर्वन्ति, अन्नादीनाम् उत्पादनं कुर्वन्ति, अथवा यन्त्रागारेषु विभिन्नयन्त्राणाम् उत्पादनं भवति, एवम् उत्पाद्यं भवति। तृतीयमस्ति संस्कार्यम्। तस्मिन्नेव जले शर्करां स्थापयतु, किञ्चित् जम्बीररसं स्थापयतु, तदा जम्बीरजलं मधुरं जलं भवति। तस्मिन् किञ्चित् संस्कारः कृतः जले, संस्कार्यम्। भोजनानि सन्ति, तण्डुलं स्वीकृत्य चूर्णं कृत्वा चूर्णीकृत्य पुनः दोसा कर्तुं शक्यते। तस्मिन् किमपि स्थापयामः, तत्सर्वमपि संस्कार्यमस्ति। विकार्यमित्युक्ते किम्? विकार्यमित्युक्ते यथा दुग्धमस्ति, क्षीरं, तस्मिन् किञ्चित् दधि स्थापयामः, तद् दुग्धस्वरूपं त्यक्त्वा दधि भवति, अतः विकार्यम्। एवं संसारस्य सर्वेषां
भोगादि विषयानां प्राप्त्यर्थं चत्वारः प्रकाराः सन्ति। परम आत्मा तथा नास्ति। आत्मा आप्यमपि नास्ति, यतः अहं स्वयमेव अस्मि। अन्यस्य प्राप्तिः करणीया चेत् आप्यं भवति। आत्मा संस्कार्यमपि नास्ति, अपितु आत्मनः उपरि अन्ये ये कुसंस्काराः सन्ति तेषां निष्कासनं करणीयमस्ति। तथैव आत्मा विकार्यमपि नास्ति। विकारः तस्य भवति यस्य उत्पत्तिः अस्ति। उत्पत्तिः नास्ति चेत् विकारः अपि न संभवति। अर्थात् अस्ति, जायते, वर्धते, विपरिणमते, विनश्यति इत्यादि षड् विकाराः सन्ति। आत्मनि आत्मनः उत्पत्तिः नास्ति, अतः आत्मनि उत्पत्त्यादि उत्पन्नं भवितुम् अथवा वर्धनं भवितुम् अथवा क्षयं प्राप्तुम् अथवा नाशं प्रति गन्तुं केऽपि विकाराः न सन्ति। अतः आत्मा स्वयं विकार्यमपि नास्ति। एवं चेत् किमपि वस्तु प्राप्तुं यदि चत्वारः प्रकाराः सन्ति, तद्विहाय अन्यः प्रकारः नास्ति, चतुर्षु आत्मनः अंतर्भूतत्वं नास्ति, तर्हि कथं प्राप्तुं शक्यते इति प्रश्नः भवति। अतः तत् प्राप्तुं शक्यते केवलं ज्ञानेन। यथा अस्माभिः बृहदारण्यके प्रार्थना कृता खलु, असतो मा सद्गमय इति साधकः प्रार्थयति, तमसो मा ज्योतिर्गमय मृत्योः मा अमृतंगमय इति प्रार्थना अस्ति। अस्तु, इदानीं जीवने किमस्ति, केवलं प्रार्थना द्वारा कार्यं न भवति। यदि किमपि प्राप्तुं, किमपि ज्ञातुम्, ज्ञानमपि यदि प्राप्तव्यमस्ति, ज्ञातव्यमस्ति चेत् तदर्थं किमपि करणीयं भविष्यति, किमपि कार्यम् आवश्यकमस्ति। एकं द्वितीयं, प्रत्येकमपि मनुष्यः सर्वदा कार्यं करोति इति पूर्वम् उक्तं, भगवता श्रीकृष्णेनापि उक्तम्। एकमपि क्षणं तथा नास्ति यदा सः जनः किमपि कार्यं न करोति इति, तदपि उक्तम्। अर्थात् कार्यं वयं सर्वदा कुर्मः, तदपि सत्यमस्ति। एतदर्थमपि किमपि करणीयमस्ति, तदपि सत्यमस्ति। अतः वेदाः यत् वदन्ति तया दृष्ट्या यदि कुर्मः तदा कर्मबन्धनानि न भवन्ति। अतः वेदेषु कर्मणाम् उपदेशः यत् क्रियते तद् अस्माकम् इच्छा अस्ति, तस्मात् माता श्रुतिः वदति अस्तु हे पुत्र क्रीडनकम् इच्छति, एतत् स्वीकरोतु। हे पुत्र निर्माणं कर्तुम् इच्छति, पश्यतु, एतया रीत्या निर्माणं भविष्यति। अतः अस्माकं यथा इच्छा भवति, वयं यदि धनं सम्पत्तिम् इच्छामः, अस्तु लक्ष्म्याः पूजनं करोतु, वेदाः वदन्ति। परन्तु लक्ष्मी तथा साक्षात् प्रसन्ना न भवति, यतः लक्ष्म्याः पतिः विष्णुः अस्ति, विष्णुं न स्मरति, डायरेक्ट अप्रोच करोति, लक्ष्मीं प्रति गच्छति, लक्ष्मी अपि पश्यति एषः तु बहु स्वार्थी अस्ति, अतः विष्णुं पूजयतु, वेदाः उपदिशन्ति। शिवं पूजयतु, वेदाः उपदिशन्ति। यत् प्राप्तुम् इच्छति, स्वर्गं प्राप्तुम् इच्छति, अस्तु तदर्थमपि उपायाः सन्ति, करोतु।
किमस्ति वयमेव स्वर्गं प्राप्तुम् इच्छामः, वयमेव लक्ष्मीं सम्पत्तिं प्राप्तुम् इच्छामः, ईश्वरः तु किमपि अन्यत् प्राप्नोतु इति चिन्तयति। तदस्ति साक्षात् ईश्वरमेव प्राप्नोतु, लक्ष्मीं प्राप्नोति, लक्ष्मीपतिं प्राप्नोति चेत् लक्ष्मी स्वयमेव आगच्छति। अतः विष्णुः किमिच्छति, लक्ष्मीपतिं मां प्राप्नोतु, लक्ष्म्याः कृते प्रार्थनां न करोतु, मां प्राप्तुं प्रार्थयतु। शिवः सर्वदा तदेव वदति, मां प्राप्नोतु, मत्तः आयुष्यं जीवनं वैभवं प्राप्तुं प्रयत्नं किमर्थं करोति, मां प्राप्नोति चेत् सर्वं प्राप्नोति। अतः अस्माकं प्राप्तुम् इच्छा अस्ति वैभवं प्राप्तुम्, अतः माता चिन्तयति अस्तु एषः वैभवमेव इच्छति, मां यदि स्वसमीपे स्थापयति चेत् कष्टं दूरं गच्छति, परन्तु तथा न चिन्तयति, अस्तु स्वीकरोतु, ईश्वरः सर्वं ददाति। परन्तु सः एव ईश्वरः यदि अस्माकं ज्ञानद्वारा ज्ञायते, प्राप्यते, तदा अस्माकं सर्वाणि कार्याणि स्वयमेव साधितानि भवन्ति। अतः अत्र कर्माणि यानि सन्ति तानि कथं करणीयानि, तत्र काचित् वैशिष्ट्यम् अस्ति, विशेषता अस्ति, किंचन वैशिष्ट्यं। किं तदा शास्त्रोक्तदृष्ट्या यदि कार्यं कुर्मः तर्हि तानि कार्याणि अस्माकं कर्मयोग निमित्तं भवन्ति। अर्थात तद्वयं कर्मयोगेन सम्पादयामः तदा ईश्वरेण सह अस्माकं योजनं यदा भवति, तानि सर्वाणि कार्याणि अस्माकम् अन्तः शुद्ध्यर्थं भवन्ति। यदि वयं स्वच्छन्दतया कुर्मः तर्हि तानि एव कार्याणि अस्माकं कृते दुःख प्राप्तये भवन्ति, बन्धन निमित्तानि भवन्ति। एतदर्थम् अत्र प्रप्रथमम् एतस्मिन् ग्रन्थे ततः एव आरम्भः अस्ति। यदा वयं प्रथमं श्लोकं द्रक्ष्यामः तदा वयं द्रष्टुं शक्नुमः। अतः आहत्य एतेषां सोपानानां वयं प्रारम्भं कुर्मः। प्रथमश्लोकः अस्ति, तस्य एकवारं किञ्चित् अभ्यासं कुर्मः। एतत् स्क्रीन् शेर् कर्तुं शक्यते? मुरलीकृष्ण अस्ति चेत् करोति चेत्, मया इदानीं न शक्यते, पठनीयं भविष्यति। मुरली अस्ति वा? अहं स्वामीजी ततः शेयर कर्तुं न शक्नोति वा? इदानीं मया किञ्चित् अहं प्रथमवारं कुर्वन् अस्मि। स्वामीजी तत्र मुरली अस्ति वा? मुरलीकृष्ण अथवा प्रयासं करोमि। अस्ति वा मुरलीकृष्ण? तदेव, तद् अन्म्यूट् करणीयं चेत् स्वयं कृत्वा वक्तव्यम्।
तर्हि अहं तत् होस्ट परिवर्तयामि वा? होस्ट मुरलीकृष्णं करोति वा अथवा मां करोति वा? भवन्तं करोमि। सः म्यूट् मध्ये अस्ति स्वामीजी। भवते करोमि, भवान् पश्यतु। किन्तु शेर् करणीयं चेत् स्वामीजी हस्ते एव अस्ति किल? आम्, अस्तु, इदानीम् एवं कुर्मः, समयः बहु नास्ति। अनन्तरं अग्रिम क्लास् तः शेर् कुर्मः। अग्रिम क्लास् तः शेर् कर्तुं पठामः। भवतु सर्वेभ्यः। अहम् एकवारं वदामि, भवन्तः श्लोकं वदामि, शृण्वन्तु। एकैकम् अक्षरं वदिष्यामि, अनन्तरम् अग्रिमसत्रतः तदपि पठिष्यामि भवतां कृते। एतावता मम आवश्यकता नासीत्। प्रथमः श्लोकः अस्ति, वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयताम् तेनेशस्य विधीयतामपचितिः काम्ये मतिस्त्यज्यताम् पापौघः परिधूयतां भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम्। एकवारं पञ्चश्लोकानामपि पठनं करोमि, तेन किञ्चित् अस्माकं परिचिताः भवन्तु श्लोकाः। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढा धीयतां शान्त्यादिः परिचीयतां दृढतरं कर्माशु सन्त्यज्यताम् सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यतां ब्रह्मैकाक्षरमर्थ्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम् वाक्यार्थश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयताम् दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मास्मीति विभाव्यतामहरहर्गर्वः परित्यज्यताम् ब्रह्मास्मीति विभाव्यतामहरः गर्वः परित्यज्यताम् देहेऽहं मतिरुच्यतां बुधजनैर्वादः परित्यज्यताम् क्षुद्व्याधिश्च चिकित्स्यतां प्रतिदिनं भिक्षौषधं भुज्यताम् स्वाद्वन्नं न तु याच्यतां विधिवशात् प्राप्तेन सन्तुष्यताम् शीतोष्णादिविषह्यतां न तु वृथा वाक्यं समुच्चार्यताम् औदासीन्यमभीप्स्यतां जनकृपा नैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमास्यतां परतरे चेतः समाधीयताम् पूर्णात्मासु समीक्ष्यतां जगदिदं तद्बाधितं दृश्यताम्
प्रकर्म प्रविलाप्यतां चितिबलान्नाप्युत्तरै श्लिष्यताम् प्रारब्धं त्विह भुज्यतामथ परब्रह्मात्मना स्थीयताम् प्रारब्धं त्विह भुज्यतामथ परब्रह्मात्मना स्थीयताम्। एते पञ्चश्लोकाः सन्ति येषाम् अध्ययनं वयं करिष्यामः। प्रतिदिनं प्रायः उच्चारणं कुर्मः, स्मरणमपि करिष्यामः। जीवने बहु उपयोगाय सन्ति। इतोपि एकनिमेषः अस्ति। प्रथमं वेदः वेदः नित्यम् अधीयताम्। अत्र अन्वयक्रमः बहु साक्षादेव अस्ति, विशेषं किमपि नास्ति। वेदः एकैकं शब्दं वयं पश्यामः चेत् वेदः नित्यम् अधीयताम् तत् उदितं कर्मसु स्वनुष्ठीयताम् तेन ईशस्य विधीयताम् अपचितिः काम्ये मतिः त्यज्यताम् पापौघः परिधूयताम् भवसुखे दोषः अनुसन्धीयताम् आत्मेच्छा व्यवसीयताम् निजगृहात् तूर्णं विनिर्गम्यताम्। पदच्छेदः अस्ति। अन्वयक्रमः बहु सरलः एव अस्ति। प्रतिपदं यदा व्याख्यानं पश्यामः तदा अन्वयक्रमः भवेत्। प्रथमं वाक्यमस्ति वेदः नित्यम् अधीयताम्। प्रथमवाक्यतः अग्रिमसप्ताहे वयं पुनः पठिष्यामः। इदानीं लघु प्रार्थनां कुर्मः। एकाम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। सर्वेभ्यः धन्यवादाः। धन्यवादः स्वामी। सर्वे किमपि केनापि किमपि वक्तव्यं चेत् अनम्यूट् कृत्वा वक्तुं शक्यते। अहमेकं प्रश्नं पश्यामि। धन्यवादाः। जी जी। एकनिमिषं भगिनी। सर्वे भवतां नामानि फोन् नम्बर् कुतः इति चाट् बाक्स् मध्ये लिखन्तु। तदा एव भवतां कृते तस्य रेकार्डिङ्ग् प्रेषयितुं शक्नोमि। अग्रिम सप्ताहतः वयम् एतस्य किं वदामि श्लोकस्य तस्य पदच्छेदस्य सर्वं प्रदर्शनं कुर्मः। तदा इतोपि सरलं भवति। भवतां नेत्रयोः पुरतः सर्वं भवति इति कारणेन वदामि। इदानीं एकनिमिषं रेकार्डिङ्ग् होस्ट् परिवर्तयति वा? एकनिमिषम्। आम् रेकार्डिङ्ग् स्थगयामि। मम नाम्नि समीपं गच्छतु। धन्यवादः स्वामी। धन्यवादः स्वामी। ओम ओम ओम। धन्यवादः। नमस्कारः।